श्री रामायणं वाल्मीकीय रामायणं बालकांडं अथ अष्टादशः सर्गः। निवृत्ते तु क्रतो तस्मिन् हयमेधे महात्मनः प्रतिगृह्या मराभागान् प्रति जग्मुर् यथागतं समाप्त दीक्षा नियमः पत्नी गण समन्वितः प्रविवेश पुरीं राजा सभृत्य वलवाहनः यथार्हं पूजितास्तेन राज्ञा च पृथिवीश्वरः मुदितः प्रययुर्देशान् प्रणम्य मुनिपुङ्गवं श्रीमतां गच्छतां तेषां सगृहाणि पुरात्ततः वलानि राज्ञां शुभ्राणि प्रहिष्टानि चकासिरे गतेषु पृथिवीशेषु राजा दशरथः पुनः प्रविवेशः पुरीं श्रीमान् पुरस्कृत्य द्विजोत्तमान् शान्तया प्रययो सार्ध्य मृष्य सिंहः सपूजितः अनुगम्य मनोराज्ञा च सानुयात्रेण धीमता एवं विसृज्य तान् सर्वान् राजा सम्पूर्णमानसः उवास सुखितस्तत्र पुत्रोत्पत्तिं विचिन्तयन् ततो यज्ञे समाप्ते तु ऋतूनां षट् समाप्त्ययुः ततश्च द्वादशे मासे चैत्रे नवममिके तिथौ नक्षत्रे दितिर्दैवत्ये शुच्च संस्थेषु पञ्चसु ग्रहेषु कर्कटे लग्ने वाक्पता विन्दुनाशः प्रोद्यमाने जगन्नाथं सर्वलोको नमस्कृतं कौसल्या जनयद् रामं दिव्यलक्ष्येण संयुतं विष्णुरर्धं महाभागं पुत्रमिक्ष्वाकुनन्दनं लोहिताक्षं महाबाहुं रक्तोष्ठं दुन्दुभिस्वनं कौसल्या सुसुवेतेन पुत्रेनामित तेजसा यथा वरेण देवाना मदितिर्वज्रपाणिना भरतो नाम कैकेय्यां यज्ञे सत्यपराक्रमः साक्षाद् विष्णुश्चतुर्भागः सर्वैः समुदितो गुणैः अतः लक्ष्मणशत्रुघ्नौ सुमित्राजनयत्सुतौ वीरौ सर्वास्त्रकुशलौ विष्णुरर्धसमन्वितौ पुष्ये जातस्तु भरतो मीनलग्ने प्रसन्नदिः सार्पे जातौ तो सौमित्रे कुलीरेभ्योदितैरवौ राज्ञः पुत्रा महात्मानस् चत्वारो यज्ञिरे पृथक् गुणवन्तोऽनुरूपाश्च रुच्या प्रोष्ठपदोपमः जगुः कलं च गन्धर्वा नन्द्रितुश्चाप्य सरोगणः देवदुन्दुभयो नेदुः पुष्पवृष्टिश्च ख्यात्पतत् उत्सवश्च महानासी दयोध्यायां जनाकुलः रथ्याश्च जनसंबाधा नटनर्तकसङ्कुलः गायनैश्च विरावीण्यो वादनैश्च तथा परेः विरेजुर्विपुलास्तत्र सर्वरत्नसमन्वितः प्रदेयांश्च ददौ राजा सूतमागधबन्धिनां ब्राह्मणेभ्यो ददौ वित्तं गोधनानि सहस्रशः अतिथ्येकादशाहं तु नाम कर्म तथा करोत् ज्येष्ठं रामं महात्मानं भरतं कैकेयीसुतं सौमित्रीं लक्ष्मणमिति शत्रुघ्नमपरं तथा वसिष्ठः परमप्रीतो नामानि कुरुते तदा ब्राह्मणान् भोजयामास पौरजानपदानपि अददद् ब्राह्मणानां च रत्नौघममलं बहु तेषां जन्म क्रियादीनि सर्वकर्माण्यकारयत् तेषां केतुरिव ज्येष्ठो रामो रतिकरः पितुः बभूव भूयो भूतानां स्वयं भूरिव सम्मतः सर्वे वेदविदः शूरः सर्वे लोकहिते रतः सर्वे ज्ञानोपसम्पन्नः सर्वे समुदिता गुणैः तेषामपि महातेजा रामः सत्यपराक्रमः इष्टः सर्वस्य लोकस्य शशाङ्कः इव निर्मलः गजस्कन्धेष्वपृष्ठे च रथचर्यासु सम्मतः धनुर्वेदे च निरतः पितुः शुश्रूषणे रतः बाल्यात् प्रभृति सन्निग्धो लक्ष्मणौ लक्ष्मीवर्धनः रामस्य लोकरामस्य भ्रातुर्ज्येष्ठस्य नित्यशः सर्वप्रियकरस्तस्य रामस्यापि शरीरतः लक्ष्मणौ लक्ष्मीसम्पन्नो बहिः प्राण इवापरः न च तेन विना निद्रां लभते पुरुषोत्तमः मृष्टमन्नमुपानीतमश्नाति न हि तं विना यदा हि हयमारूढो मृगयां याति राघवः अथैनं पृष्ठतोभ्येति सधनुः परिपालयन् भरतस्यापि शत्रुघ्नौ
लक्ष्मणावर जो हि सह प्राणे प्रियतरो नित्यं तस्य चासी तथा प्रियः स चतुर्भिर् महाभागैः पुत्रैर् दशरथः प्रियैः बभूवः परमप्रीतो देव्यैरिव पितामहः ते यदा ज्ञानसंपन्नः सर्वैः समुदिता गुणैः ह्रीमन्तः कीर्तिमन्तश्च सर्वज्ञादीर्घदर्शिनः तेषामेवं प्रभावाणां सर्वेषां दीप्ततेजसां पिता दशरथो हृष्टो ब्रह्मालोकाधिपो यथा ते चापि मनुजव्याघ्रा वैदिकाध्ययने रतः पितृशुश्रूषणरता धनुर्वेदे च निष्ठितः अथ राजा दशरथस्तेषां दारक्रियां प्रति चिन्तयामास धर्मात्मा सोपाध्याय सबान्धवः तस्य चिन्तयमानस्य मन्त्रिमध्ये महात्मनः अभ्यागच्छन् महातेजा विश्वामित्रो महामुनिः सराज्ञो दर्शनाकांक्षी द्वाराध्यक्षानुवाचः शीघ्रमाख्यात मां प्राप्तं कौशिकं गाधिनः सुतं तच्छ्रुत्वा वचनं तस्य राज्ञो वेश्मा प्रदद्रभुः सम्भ्रान्त मनसः सर्वे तेन वाक्येन चोदितः ते गत्वा राजभवनं विश्वामित्र मृषिं तदा प्राप्तमावेदयामासुर्नृपयाक्षे कवे तदा तेषां तद्वचनं श्रुत्वा सुपुरोदः समाहितः प्रत्युज जगाम संहृष्टो ब्राह्मणामिव वासवः स दृष्ट्वा ज्वलितं दीप्त्या तापसं संसृतव्रतं प्रहिष्टवदनो राजा ततोर्घ्यमुपहारयत् स राज्ञः प्रतिगृह्यार्धं शास्त्रदृष्टेन कर्मणा कुशलं चाब्बयं चैव पर्यपृच्छन्नराधिपं पूरे कौसे जनपदे बान्धवेषु सुहृत्सु च कुशलं कौशिकौराज्ञ पर्यपृच्छत्सुधार्मिकः अपि ते संनतः सर्वे सामन्तरिपुबोजितः दैवं च मानुषं चैव कर्म ते साध्वनुष्ठितं वसिष्ठं च समागम्य कुशलं मुनिपुङ्गवः ऋषिंश्च तान् यथा न्यायं महाभाग उवाचः ते सर्वे हृष्टमनसस्तस्य राज्ञो निवेशनं विविशुः पूजितास्तेन निषेधुश्च यथार्हतः अथ हृष्टमना राजा विश्वामित्रं महामुनिम् उवाच परमोदारो हृष्टस्तमभिपूजयन् यथा मृत्यस्य सम्प्राप्तिर्यथा वर्षमनुदके यथा सदृशदारेषु पुत्रजन्मा प्रजस्य वै प्रणष्टस्य यथा लाभो यथा हर्षो महोदयः तथैवागमनं मन्ये स्वागतं ते महामुने कं च ते परमं कामं करोमि किमुहर्षितः पात्रभूतोऽसि मे ब्रह्मन् दिष्टया प्राप्तोऽसि मानद् अद्य मे सफलं जन्म जीवितं च सुजीवितं यस्माद्विप्रेन्दमद्राक्षं सुप्रभाता निशा मम पूर्वं राजर्षि शब्देन तपसा द्योतित प्रभः ब्रह्मर्षि त्वमनुप्राप्तः पूज्योऽसि बहुधा मया तदद्भूतमभूद्विप्र पवित्रं परमं मम शुभक्षेत्रगतश्चाहं तव सन्दर्शनात् प्रभो ब्रूहि यत् प्रार्थितं तुभ्यं कार्यमागमनं प्रति इच्छाम्यनुगृहीतोऽहं त्वदर्थं परिवृद्धये कार्यस्य न विमर्शं च गन्तुर्मर्हसि सुब्रत कर्ता चाहमशेषेण दैवतं हि भवान् मम चायमनुप्राप्तो महानभ्युदयो द्विज तवागमनजः कृत्स्नो धर्मश्चानुत्तमो द्विज इति हृदयसुखं निशम्य वाक्कं श्रुतिसुखमात्मवता विनीतमुक्तं प्रथितगुणयसा गुणैर्विशिष्टः परमऋषिः परमं जगामहर्षम्। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे अष्टादशः सर्गः।